चन्द्रबिम्बसमाकारं वञ्चितार्थप्रदायकं हनुमत्सेवितं ध्यायेत् सौन्दर्ये काण्ड उत्तमे। श्रीमद्वाल्मीकिरामायण सुन्दरकाण्ड प्रथमसर्ग सागरलङ्घनम्। ततो रावणनीतायाः सीतायाः शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पथि दुष्करं निष्प्रतिद्वन्द्वं चिकीर्षन् कर्मवानरः समुदग्रशिरोग्रीवो गवां पतिरिवा बभौ अथ वैडूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचारा यथा सुखं द्विजान् वित्रासयन् धीमानुरसापादपान् हरन् मृगांश्चासुबुहन् निघ्नन् प्रवृद्ध इव केसरी नीललोहितमाञ्जिष्ठपत्रवर्णैः सितासितैः स्वभावविहितैश्चित्रैः धातुभिः समलङ्कृतं कामरूपिभिराविष्टमभीक्ष्णं सपरिच्छदैः यक्षकिन्नरगन्धर्वैः देवकल्पैश्च पन्नगैः स तस्या गिरिवर्यस्या तलेनागवरायुते तिष्ठन् कपिवरस्तत्र हृदे नाग इवा बभौ स सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिं कृत्वा चकारगमने मतिम् अञ्जलिं प्राण्मुखः कुर्वन् पवनायात्मयोनये ततो हि ववृधे गन्तुं दक्षिणो दक्षिणां दिशं प्लवङ्गाप्रवरैर्दृष्टः प्लवने कृतनिश्चयः ववृधे रामवृद्ध्यर्थं समुद्र इव पर्वसु निष्प्रमाणशरीरः सन् ललिङ्घा ईशुरर्णवं बाहुभ्यां पीडयामास चरणाभ्यां च पर्वतं स च चालाचलश्चापि मुहूर्तं कपिपीडितः तरूणां पुष्पिताघ्राणां सर्वं पुष्पमशातयत् तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वतः संवृतः शैलो बभो पुष्पमयो यथा तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः सलिलं सम्प्रसुस्रावा मदं मत्त इव द्विपः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रेतिर्निर्वर्तयामासा काञ्चनाञ्जनराजतीः मुमोचा च शिलाशैलो विशाला सुमनःशिलाः मध्यमेनार्चिषा जुष्टो धूमराजीरिवानलः गिरिणा पीड्यमानानि सर्वतः गुहाविष्टानि भूतानि विनेदुर्विकृतैः स्वरैः समहासत्त्वसन्नादः शैलपीडानिमित्तजः पृथिवीं पूरयामासा दिशश्चोपवनानि च शिरोभिः पृथिवीः सर्पा व्यक्तस्वस्तिकलक्षणैः वमन्तः पावकं घोरं ददंशुर्दशनैः शिलाः तास्तदा सविशैर्दृष्टाः कुपितैस्तैर्महाशिलाः जज्वलुः पावकोद्दीप्ता बिभिदुश्च सहस्रधा यानि चौषधजालानि तस्मिन् जातानि पर्वते विषघ्नान्यपि नागानां न शेकुः शमितुं विषं भिद्यतेयं गिरिर्भूतैः इति मत्वा तपस्विनः त्रस्ता विद्याधरस्तस्मादुत्पेतुः स्त्रीगणैः सह पानभूमिगतं हित्वा हैममासावभाजनं पात्राणि च महार्हाणि करकांक्षा हिरण्मयान् लेह्यानुच्छावचान् भक्ष्यान् मांसानि विविधानि च आर्षभाणि च चर्माणि खड्गांशा कनकत्सुरोन् कृतकण्ठगुणाः क्षीबा रक्तमाल्यानुलेपनाः
रक्ताक्षा पुष्कराक्षाश्च गगनं प्रतिपेदिरे हारनोपुरकेयोरापारिहार्यधरा स्त्रियः विस्मिता सस्मितास्तस्तोराकाशे रमणैः सह दर्शयन्तो महाविद्यां विद्याधरमहर्षयः सप्रियास्तस्तुराकाशे वीक्षांश्चक्रुश्च पर्वतम् शुश्रुवश्च तदा शब्दां ऋषीणां भावितात्मनां चारणानां च सिद्धानां स्थितानां विमलेम्बरे एष पर्वतसङ्काशो हनुमान्मारुतात्मजः तितिर्षति महावेगः सागरं मकरालयम् रामार्थं वानरार्थं च चिकीर्षन् कर्म दुष्करं समुद्रस्य परं पारं दुष्प्रापं प्राप्तुमिच्छति इति विद्याधरा श्रुत्वा वचस्तेषां तपस्विनां तमप्रमेयं ददृशुः पर्वते वानरर्षभं दुधुविमे च सरो रोमाणि च कम्पे चाचलोपमः ननादासु महानादं महानिवतो यदः आनुपूर्व्येण वृत्तं चालाङ्गूलं रोमभिश्चितम् उत्पतिष्यन् विचिक्षेपा पक्षिराज इवोरगं तस्य लाङ्गूलमाविद्धम् अतिवेगस्य पृष्ठतः ददृशे गरुडेनेवा ह्रियमाणो महोरगः बाहु संस्तम्भयामासा महापरिघसन्निधौ ससाद च कपिः कट्यां चरणौ सञ्चुकोच च संहृत्या च बभौ श्रीमांस्तथैव च शिरोधरां तेजः सत्त्वं तथा वीर्यं मा विवेशा स वीर्यवान् मार्गमालोकयन् दूरादूर्ध्वं प्रणिहिते क्षणः रुरोधा हृदये प्राणानाकाशमवलोकयन् पद्भ्यां दृढमवस्थानं कृत्वा सा कपिकुञ्जरः निकुञ्च्याकरणौ हनुमान्मुत्पतिष्यन्महाबलः वानरान् वानरश्रेष्ठः इदं वचनमब्रवीत् यथा राघवनिर्मुक्तः शरश्वसनविक्रमः गच्छेतद्वद्गमिष्यामि लङ्कां रावणपालितां न हि द्रक्ष्यामि यदि तां लङ्कायां जनकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयं यदि वा त्रिदिवे सीतां न द्रक्ष्यामि कृतश्रमः बद्ध्वा राक्षसराजानामानयिष्यामि रावणं सर्वथा कृतकार्योऽहम् एष्यामि सह सीतया आनयिष्यामि वा लङ्कां समुत्पाट्य स रावणम् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः उत्पपाताथ वेगेन वेगवान् विचारयन् सुपर्णमिव चात्मानं मेने सा कपिकुञ्जरः समुत्पतति तस्मिंस्तु वेगात्तेन गरोहिणः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः को यष्टिभकान् पादपान् पुष्पशालिनः उद्वहन्नूरुवेगेन जगामा विमलेम्बरे ऊरुवेगोद्धता वृक्षा मुहूर्तं कपिमन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः तदूरुवेगोन्मथिताः सालाश्चान्येन गोत्तमाः अनुजग्मुर्हनुमन्तं सैन्या इव महीपतिं सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः हनुमान् पर्वताकारो बभूवाद्भुतदर्शनः सारवन्तोऽथ ये वृक्षान्यमज्जल्लवणाम्भसि भयादिव महेन्द्रस्य पर्वतावरुणालये स नानाकुसुमैः कीर्णः कपिः साङ्कुरकोरकैः शुशुभे मेघसङ्काशः खद्योतैरिव पर्वतः
विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः अवशीर्यन्त सलिले निवृत्ता सुहृदो यथा लघुत्वेनोपपन्नं तद्विचित्रं सागरे पतत् द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं पुष्पौघेनानुविद्धेन नानावर्णेन वानरः बभौ मेघा इवोद्यन्वै विद्युद्गणविभूषितः तस्य वेगसमाधूतैः पुष्पैस्तोयमदृश्यत ताराभिरभिरामाभिरुदिताभिरिवाम्बरं तस्याम्बरगतौ बाहू ददृशा ते प्रसारितौ पर्वताग्राद्विनिष्क्रान्तौ पञ्चास्याविवपन्नगौ पिबन्निव बभौ श्रीमान् सोर्मिमालं महार्णवं पिपासोरिव चाकाशं ददृशे सा महाकपिः तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने सम्प्रकाशेते पर्वतस्ताविवानलौ पिङ्गे पिङ्गाक्षमुख्यस्या बृहति परिमण्डले चक्षुषी सम्प्रकाशेते चन्द्रसूर्यामि विमोदितं मुखं नासिकया तस्या ताम्राया ताम्रमा बभौ सन्ध्यया समभिस्पृष्टं यथा सूर्यस्य मण्डलं लाङ्गूलाञ्च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः लाङ्गूलचक्रेण महान् शुक्लदंस्रो नीलात्मजः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः स्पिग्देशेनाभिमताम्रेण रराजा स महाकपिः महता दारितेनेवा गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तरगतो वायुर्जीमोत इव गर्जति खेयता निपतन्त्युल्का ह्युत्तरान्ताद्विनिसृताः दृश्यते सानुबन्धा च तथा सा कपिकुञ्जरः पतत्पतङ्गसङ्काशो व्यायतः शुशुभे कपिः प्रवृद्धा इव मातङ्गः कक्ष्याया बध्यमानया उपचरिष्ठाच्छरीरेणाच्छायया चावगाढया सागरे मारुताविष्ठा नौरिवासी तदा कपिः यं यं देशं समुद्रस्य जगामास महाकपिः स तस्योरुवेगेन सोन्मादा इव लक्ष्यते सागरस्योर्मिमालानामुरसा शैलवश्मना अभिघ्नं स्तु महावेगः पुप्लुवे सा महाकपिः कपिवातश्च बलवान् मेघवातश्च निःसृतः सागरं भीमनिर्घोषं कम्पयामास तुर्भृशं विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्भसः पुप्लुवे कपिशार्दूलो विकरन्निव रोदसी मेरुमन्दरसङ्काशानुद्गतान् समहार्णवे अत्यक्रामन्महावेगास्तरङ्गान् गणयन्निव तस्य समुद्भूतं जलदं तदा अम्बरस्तं बिबभ्राजा शारदभ्रमिवाततम् तिमिनग्रझषाः कूर्मा दृश्यन्ते विवृतास्तदा वस्त्रापकर्षणेनेव शरीराणि शरीरिणां प्लवमानं समीक्ष्याथा भुजङ्गाः सागरालयाः व्योम्निं तं कपिशार्दूलं सुपर्ण इति मेनिरे दशयोजनविस्तीर्णा 300 योजनयामायत छाया वानरसिंहस्य जले चारुतराभवत् श्वेतभ्रगनराजीवा वायुपुत्रानुगामिनी तस्य सा शुशुभे छाया वितता लवणाम्भसि शुशुभे स महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः
आपाते पक्षिसङ्घानां पक्षिराज इवा बभौ हनुमान् मेघजालानि प्रकर्षन्मारुतो यथा प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते पाण्डुरारुणवर्णानि नीलमाञ्जिष्टकानि च कपिना कृष्यमाणानि महाभ्राणि च काशिरे प्लवमानं तु तं दृष्ट्वा प्लवङ्गं त्वरितं तदा ववृषुः पुष्पवर्षाणि देवगन्धर्वचारणाः ततापानहितं सूर्यः प्लवन्तं वानरेश्वरं सिषेवे च तदा वायो रामकार्यार्थसिद्धये ऋषयस्तुष्टुश्चैनं प्लवमानं विहाय स जगुश्चादेवगन्धर्वाः प्रशंसन्तो महोजसं नागाश्चातुष्टुवुर्यक्षा रक्षांसि विबुधा खगाः प्रेक्ष्याकाशे कपिवरं सहसा विगतक्लमम् तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति इक्ष्वाकुकुलमानार्थी चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः इक्ष्वाको सचिवश्चायं नावसीदितुमर्हति तथा मया विधातव्यं विश्रमेत यथा कपिः शेषञ्च मयि विश्रान्तः सुखेनातिपतिष्यति इति कृत्वा मतिं साध्वीं समुद्रश्चन्नमम्भसि हिरण्यनाभं मैनाकम् उवाच गिरिसत्तमं त्वमिहासुरसङ्घानां पातालातलवासिनां देवराज्ञा गिरिश्रेष्ठा परिगः सन्निवेशितः त्वमेषां जातवीर्याणां पुनरेवोत्पतिष्यताम् पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगोर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुं तस्मात् सञ्चोदयामि त्वामुत्तिष्ठ नगसत्तम स एषा कपिशार्दूलास्त्वामुपैष्यति वीर्यवान् हनुमान् रामकार्यार्थं भीमकर्माखमाप्लुतः अस्य तत्साह्यं मया कार्यम् इक्ष्वाकुहितवर्तिनः मम हीक्ष्वाकवः पूज्याः परं पूज्यतमास्तव कुरु साचिव्यमस्माकं ननः कार्यमतिक्रमेत् कर्तव्यामकृतं कार्यं सतां मन्युमुदीरयेत् सलिलादूर्ध्वमुत्तिष्ठा त्वेषा कपिस्त्वयि अस्माकमथितश्चैव पूज्यश्चाप्लवताम्बरः चामीकरमहानाभा देवगन्धर्वसेविता हनुमांस्त्वयि विश्रान्तः ततः तेषां गमिष्यति काकुस्तास्यानृशंस्यञ्च मैथिल्याश्च विवासनं श्रमं चाप्लवगेन्द्रस्य समीक्षोत्तातुमर्हसि काकुस्तस्य हिरण्यनाभो मैनाको निशम्य लवणाम्भसः उत्पपाता जलात्तूर्णं महाद्रुमलतायुतः ससागरजलं भित्त्वा बभूवाभ्युत्थितस्तदा यथा जलधरं भित्त्वा दीप्ता रश्मिर्दिवाकरः स महात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः शातकुम्भामयै शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैरालीखद्भिरावाम्बरं तप्तजाम्बोनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशम् अभवत् काञ्चनप्रभं जातरोपमयैः शृङ्गैः भ्राजमानैः स्वयंप्रभैः आदित्यशतसङ्काशः शोभवद्गिरिसत्तमः तमुत्थितमसङ्गेन हनुमान्
हनुमानग्रतस्थितं मध्ये लवणतो यस्या विघ्नोऽयमिति निश्चितः सा तमुच्छ्रितमर्थ्यर्थं महावेगो महाकपिः उरसा पातयामासा जीमूतामिव मारुतः स तथा पतितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्या कपेर्वेगं जहर्ष जननाद च तमाकाशगतं वीरम् आकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यम् अब्रवीत् पर्वतः कपिं मानुषं धारयन् रूपम् आत्मानः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तमं निपत्या मम शृङ्गेषु विश्रमस्व यथा सुखं राघवस्य कुले जातैरुदितः परिवर्धितः सत्वां रामहिते युक्तं प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यम् एष धर्मः सनातनः सोऽयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानाच्छतो प्रचोदितः योजनानां शतं चापि कपिरेषाख्यमाप्लुतः तवासानुषु विश्रान्तः शेषं प्रक्रमतामिति तिष्ठत्वं हरिशार्दूला मयि विश्रम्य गम्यतां तदिदं गन्धवत्स्वादो कन्दमूलफलं बहु तदा स्वाद्या हरिश्रेष्ठा विश्रम्याशो गमिष्यसि अस्माकमपि सम्बन्धः कपिमुख्य त्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मजा तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जरा अतिथिः किल पूजार्हः प्राकृतोऽपि विजानत धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जरा पूजिते त्वयि धर्मज्ञा पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणं पूर्वं कृतयुगे ताता पर्वतः पक्षिणो भवन् तेभिः जग्मुर्दिशः सर्वा गरुडानिलवेगिनः ततस्तेषु प्रयातेषु देवसङ्घासहर्षिभिः भूतानि च भयं जग्मुस्तेषां पतनशङ्कया ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षंश्चिच्छेदवज्रेण तत्र सहर्षशः स मामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मना अस्मिन् लवणतो ये च प्रक्षिप्तः प्लवकोत्तम गुप्तपक्षासमुग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्यो हि मम मारुतः त्वया मे ह्येष सम्बन्धः कपिमुख्यमहागुणः अस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमनाः कर्तुं त्वमर्हसि महाकपे श्रमं मोक्षय पूजाञ्च ग्रहणा कपि सत्तमः प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपिश्रेष्ठास्तं नगोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरेषोपनीयतां त्वरते कार्यकालो मे ह्यश्चाप्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थाता व्यमिहान्तर इत्युक्त्वा पाणिना शैलामालभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव सपर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिराशिर्भिरनिलात्मजः अथोर्ध्वं दूरमुत्पत्त्या हित्वा शैलमहार्णवौ पितुः पन्थानमास्थाय जगामाविमलेम्बरे ततश्चोर्ध्वगतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निरालम्बे जगामाविमलेम्बरे
तद्विधीयं हनुमतो दृष्ट्वा कर्म दुष्करं प्रशशंसुस्सुरा सर्वे सिद्धाश्चापरमर्षयः देवताश्चाभवन् हृष्टाः तत्र स्तस्य कर्मणा काञ्चनस्यासुनाभस्या सहस्राक्षश्च वासवः उवाच वचनं श्रीमान् परितोषात् गद्गदं सुनाभं पर्वतश्रेष्ठं स्वयमेवाशचीपतिः हिरण्यनाभशैलेन्द्रापरितिष्ठोऽस्मि ते भृशम् अभयं ते प्रयच्छामि तिष्ठ सौम्य यथा सुखं साह्यं कृतं त्वया सौम्या विक्रान्तस्य हनोमतः क्रमतो योजनशतं निर्भयस्याभयेति भये सति रामस्येषा हितायैवा याति दाशरथेर्हरिः सक्रियां कुर्वता तस्या तोषितोऽस्मि भृशं त्वया ततः प्रहर्षमगमद्विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुं स वै दत्तवरः शैलो बभूवावस्थितस्तदा हनोमांशामुहूर्तेनाव्यतिचक्रामसागरं ततो देवाः स गन्धर्वाः सिद्धाश्चापरमर्षयः अब्रुवन् सूर्यसङ्काशां सुरसां नागमातरम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि हनुमान्नाम तस्य त्वं मुहूर्तं विघ्नमाचर राक्षसं रूपमास्थाय सुघोरं पर्वतोपमं दंष्ट्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशं बलमिच्छामहे ज्ञातुं भूयश्चास्यापराक्रमं त्वां विजेष्यत्युपायेन विशदां वा गमिष्यति एवमुक्ता तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रति राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहं प्लवमानं हनुमन्तम् आवृत्येदमुवाचः मम भक्ष्यप्रदिष्टस्त्वामीश्वरैर्वानरर्षभ अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम् एवमुक्तः सुरसया प्राञ्जलिर्वानरर्षभः प्रहृष्टवदनः श्रीमान् सुरसां वाक्यमब्रवीत् रामो दाशरथिः श्रीमान् प्रविष्टो दण्डकावनं लक्ष्मणेन स भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्या विषक्तस्या बद्धवैरस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्या सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्या साह्यं विषयवासिनी अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेन्मां कश्चिदेशावरो मम तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् बलं जिज्ञासमाना वै नागमाता हनुमतः प्रविश्य वदनं मेद्या गन्तव्यं वानरोत्तमं वर एषा पुरा दत्तो मम धात्रेति सत्वरा व्यादाया वक्त्रं विपुलं स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः अब्रवीत् कुरु वै वक्त्रं येन मां विषहिष्यसे इत्युक्त्वा सुरसा क्रुद्धो दशयोजनमायतः दशयोजनविस्तारो बभूव हनुमांस्तदा तं दृष्ट्वा मेघसङ्काशं दशयोजनमायतं चकारासुरसाप्यास्यं विंशद्योजनमायतं हनुमांस्तु ततः क्रुद्धः त्रिंशद्योजनमायुतः चकारासुरसा वक्त्रं चत्वारिंशस्तथायतं बभूव हनुमान् वीरः पञ्चाशद्योजनोच्छ्रितः चकारसुरसा वक्त्रं षष्टियोजनमायतं तथैव हनुमान् वीरः सप्ततियोजनोच्छ्रितः चकारसुरसा वक्त्रम् अशीतियोजनायतं हनुमानचलप्रख्यो 90 योजनोच्छ्रितः
चकारसुरसा वक्त्रं शतयोजनमायतं तद्दृष्ट्वा व्यादितं चास्यं वायुपुत्रः सुबुद्धिमान् दीर्घजिह्वं सुरसया सुघोरं नरकोपमं स संक्षिप्यात्मनः कायं जीमूता इव मारुतिः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः सोऽभिपात्याशु तद्वक्त्रं निष्पत्या च महाजवः अन्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणि नमोऽस्तु ते गमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्थसिद्धैर्हरिश्रेष्ठा गच्छ सौम्या यथा सुखं समानयस्व वैदेहीं राघवेण महात्मना तृतीयं हनुमतो दृष्ट्वा कर्मसु दुष्करं साध्विति भूतानि प्रशशंस्तुस्तदा हरिं जगामाकाशमाविश्या वेगेन गरुडोपमः सेविते वारिधाराभिः पतगैश्चानिषेविते चरिते कैशिकाचर्यैरावतनिषेविते सिंहकुञ्जरशार्दूलापतगोर्गवाहनैः विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते वज्राशनिसमाघातैः पावकैरुपशोभिते कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरलङ्कृते वहता हव्यमत्यर्थं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्का तारागणविभूषिते महर्षिगणगन्धर्वा नागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिषेविते देवराजगजाक्रान्ते चन्द्रसूर्यापथे शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीरैः विद्याधरगणैर्वरैः जगामा वायुमार्गे च गरुत्मानिव मारुतिः हनुमान् मेघजालानि प्रकर्षन्मारुतो यथा कालागरुसवर्णानि रक्तपीतासितानि च कपिना कृष्यमाणानि महाभ्राणी च काशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रावृषीन्दुरिवा भाति निष्पतन् प्रविशं सदा प्रदृश्यमानः सर्वत्र हनुमान्मारुतात्मजः भेजेम्बरं निरालम्बं लम्बपक्ष इवाद्रिराट् प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामासा प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाशित इदं हि मे महत्सत्त्वं चिरस्यावशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पुङ्गूकृत पराक्रमः प्रतिलोमेन वातेन महानौरिव सागरे तिर्यगोर्ध्वमधश्चैव वीक्षमाणस्ततः कपिः ददर्श समहत्सत्त्वम् उत्थितं लवणाम्भसः तद्दृष्ट्वा चिन्तयामासा मारुति विकृताननं कपिराजेन कथितं सत्त्वमुद्भूतदर्शनं छायाग्राही महावीर्यं तदिदं नात्र संशयः सतां बुद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्धत महाकायः प्रावृषीवा बलाहकः तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रासारयामासा पातालान्तरसन्निभं घनराजीव गर्जन्ती वानरं समभिद्रवत् स ददर्शा ततस्तस्या विवृतं सुमहन्मुखं कायमात्रं च मेधावी मर्माणि च महाकपिः स तस्या विवृते वक्त्रे वज्रसंहननः कपिः
संक्षिप्यामुहुरात्मानं निपपाता महाबलः आस्ये तस्या निमज्जन्तं ददृशुः सिद्धचारणाः ग्रस्यमानं यथा चन्द्रं पूर्णं पर्वणि राहुणा ततस्तस्या नखैः तीक्ष्णैः मर्माण्युत्कृत्य वानरः उत्पपाताथ वेगेन मनः सम्पातविक्रमः तं तु दृष्ट्या च धृत्या च दाक्षिण्येनानिपात्य हि सा कपिप्रवरो वेगाद्ववृधे पुनरात्मवान् हृतहृत्सा हनुमतः पपाता विधुराम्भसि स्वयं भूमिवेव हनुमान् सृष्ट्वास्तस्या विनाशने तां हतां वानरेणाशो पतितां वीक्ष्य सिंहिकां भूतान्याकाशचारिणी तमोचुः प्लवगोत्तमं भीमामद्याकृतं कर्म महत्सत्त्वं त्वया हतं साधयार्थमभिप्रेतं वरिष्ठं प्लवताम्बर यस्या त्वेतानि चत्वारि वानरेन्द्र यथा तव स्मृतिर्धृतिर्मतिर्दाक्ष्यं सकर्मसु न सीदति सतैः सम्भावितः पूज्यैः प्रतिपन्नप्रयोजनं जगामाकाशमाविश्य पन्नगाशनवत्कपिः प्राप्ता भूयिष्ठपारस्तो सर्वतः प्रतिलोकयन् योजनानां शतस्यान्ते वनराजिं ददर्श च पतन्नेवा विविधद्रुमभूषितं द्वीपं शाखामृगश्रेष्ठो मलयोपवनानि च सागरं सागरानूपं सागरानूपजान् द्रुमान् सागरस्य च पत्नीनां मुखान्यपि विलोकयन् समहामेघसङ्काशं समीक्षात्मानमात्मवान् निरुन्धन्तमिवाकाशं चकारामतिमान्मतिं कार्यवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः मयि कौतूहलं कुर्यान् इति मेने महाकपिः ततः शरीरं संक्षिप्य तन्महीधरसन्निभं पुनः प्रकृतिमापेदे वीतमोह इवात्मवान् तद्रूपमतिसंक्षिप्य हनुमान् प्रकृतौ स्थितः स्त्रीन् क्रमानिव विक्रम्य बलिवीर्यहरो हरिः स चारुनानाविधरूपधारी परं समासाद्य समुद्रतीरं परैरशक्यः प्रतिपन्नरूपः समवेक्षितार्थः ततः सलम्बस्य गिरे समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालनकनारिकेले महाद्रिकूटा प्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिराजमूर्ध्नि कपिस्तु तस्मिन्निपपातपर्वते विधूय रूपं यथयन् मृगद्विजान् ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनं निपत्य तीरे च महोदधेस्तदा ददर्श लङ्कामरावतीमिव ओम तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे सागरलङ्घनं नाम प्रथमः सर्गः।